जी। हरिओम जी। हरिओम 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 हरिओम। हरिओम। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीन्नाम वित्रयवतु गणेशाय नमः। सरस्वती नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 शिक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्तानः इत्युक्तः शिक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसम् अतातः सगुंहिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् तामः सगुंहिता इत्याचक्षते अथाधिलोकम् पृथिवीपूर्वरूपम् धौरुत्तररूपम् आकाशः सन्धिः वायुः सन्धानम् इत्यधिलोकम् अथाधिज्योतिषम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आपः सन्धिः वैद्युतः सन्धानम् इत्यतिज्योतिषम् अथाधिविद्यम् आचार्यः पूर्वरूपम् अन्ते वासुत्तररूपम् विद्या सन्धिः प्रवचनगुं सन्धानम् इत्यतिविध्यम् अधाधिप्रजम् माता पूर्वरूपम् पितोत्तररूपम् प्रजा सन्धिः प्रजननगुं सन्धानम् इत्यधिप्रजम् अथाध्यात्मम् अदराहणुः पूर्वरूपम् उत्तराहणुरुत्तररूपम् वाक् सन्धिः जिह्वा सन्धानम् इत्यध्यात्मम् इति मामः सगुंहिताः य एवमेता महासगुंहिता व्याख्याता वेद संदीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यश्चन्दसां वृषभो विश्वरूपः छन्दोभ्योऽद्यमृतात् सम्बभूव तमेन्द्रो मेधया आस्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय आवहन्ति वितन्वानां कुर्वाणा चिरमात्मनः
तासागंसि ममगावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह ओमशां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिण स्वाहा विमायन्तु ब्रह्मचारिण स्वाहा प्रमायन्तु ब्रह्मचारिण स्वाहा तमायन्तु ब्रह्मचारिण स्वाहा शमायन्तु ब्रह्मचारिण स्वाहा यशोजने सानि स्वाहा श्रेयान्वस्य सोऽसानि स्वाहा तं त्वा भग प्रविशानि स्वाहा समा भग प्रविश स्वाहा तस्मिन् सहस्रशाके निबगाहं त्वयि मृजे स्वाहा यतापः प्रपथायन्ति यथा मासा अहर्जरम् एवं मां ब्रह्मचारिणः दातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमावाहि प्रमापद्यस्व भूर्भुवः सुवर्ति वा एतास्तिस्रो व्याहृतयः तासामुहस्मैतां चतुर्थी महाचमस्य प्रवेदयते मह इति तद्ब्रह्म स आत्मा अंगान्यन्य देवता आह भूरिति वा अयं लोकः भुवयित्यन्तरिक्षं सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमा आह चन्द्रमसा वाव सर्वाणि ज्योतिगुंषि महीयन्ते भूरिति वा ऋचः भुव इति सामानि सुवरिति यजुगुंषि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एताश्चतस्रश्च धूर्ता चतस्रश्चतस्रो व्याहृतयः तायो वेद स वेद ब्रह्म सर्वे एस्मै देवा बलिमा वहन्ति स य एषो ओंतः हृदय आकाशः तस्मिन् अयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एषस्तन इवावलम्बते सेन्द्रयोनिः यत्तासौ केशान्तो विवर्तते व्यपौह्य शीर्षकपाले पूरित्यग्नौ प्रतितिष्ठति भुव इति वायो सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वारा आज्यम् आप्नोति मनसस्पतिं वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मप्राणारामं मन आनन्दं शान्तिः समृतममृतम् इति प्राचीनलोक्योपास्व पृथिव्यन्तरिक्षं द्यौर्दिशो वान्तरदिशाः अग्निर्
वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मम् प्राणो व्यानो पान उदानः समानः चक्षुश्रोत्रं मनो वाक्पक् चर्ममागः सग्स्नावास्ति मज्जा ये ददिविदाय ऋषिरवोचत् पाङ्क्तं वा इदगुं सर्वं पाङ्क्ते नैव पाङ्क्तग्स्पृणोतीति ओमिति ब्रह्म ओमितीतगुं सर्वं ओमित्येतदनुकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओगुंशोमिति शस्त्राणि शगुंसन्ति ओमित्यध्वर्युः प्रतिघरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्ष्यन्नाह ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च शमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतितयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचारातीतरः तप इति तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने ये वेति नाको मौद्गल्यः तद्धि तपः पठमल जी जी हरिओम जी। अहं वृक्षस्य रेरिव अहं वृक्षस्य रेरिव अहं वृक्षस्य रेरिव कीर्तिः पृष्ठं गिरेरिव कीर्तिः पृष्ठं गिरेरिव कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्रो ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि वाजिनीव जी और तरफ जी वाजिनीव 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 स्वमृतमस्मि स्वामृतमस्मि स्वामृतमस्मि वाजिनीव स्वमृतमस्मि वाजिनीव स्वमृतमस्मि वाजिनीव स्वमृतमस्मि ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणगुं सवर्क्षसम् द्रविणगुं
द्रविणगुं सवर्चसम् द्रविणगुं सवर्चसम् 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 द्रविणगुं सवर्चसम् द्रविणगुं सवर्चसम् द्रविणगुं सवर्चसम् सुमेधा अमृतोक्षितः सुमेता अमृतोषितः सुमेता अमृतोषितः सुमेधा अमृतोक्षितः सुमेता अमृतोषितः सुमेता अमृतोषितः इति त्रिशङ्गोर्वेदानुवचनम् इति त्रिशङ्कोर्वेदानुवचनम् इति त्रिशङ्कोर्वेदानुवचनम् इति त्रिशङ्गोर्वेदानुवचनम् इति त्रिशङ्कोर्वेदानुवचनम् इति त्रिशङ्कोर्वेदानुवचनम् वेदमनुध्याचार्यो वेदमनुश्चाचार्यो वेदमनुश्चाचार्यो देवासिनमनुषास्ति देवासिनमनुच्छास्ति देवासिनमनुच्छास्ति புக்க பாருங்க ஆனா நான் என்ன சொல்றேனோ எப்படி சொல்றேனோ அப்படிதான் சொல்றேன் Okay. अन्तेवासिनमनुषास्ति अन्तेवासिनमनुच्छास्ति अन्तेवासिनमनुच्छास्ति वेदमनुच्याचार्योऽन्तेवासिनमनुषास्ति वेदमनुच्याचार्योऽन्तेवासिनमनुच्छास्ति वेदमनुच्याचार्यो देवासि जी उधर जी वेदमनुच्याचार्योऽन्तेवासिनमनुषास्ति वेदमनुच्याचार्यो देवासिनमनुच्छास्ति वेदमनुच्याचार्यो देवासिनमनुच्छास्ति सत्यं वद सत्यं वद सत्यं वद வத வந்து ரொம்ப சாஃப்டா வத இல்ல வத மினிமம் சத்யம் சத்யம் வத सत्यं वद सत्यं वद धर्मं चर धर्मं चर धर्मं चर स्वाध्याय आन्मा प्रमदः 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 आचार्याय प्रियं धनमाहृत्य आचार्य ओके आचार्याय प्रियं धन आचार्याय प्रियं धन आचार्याय प्रियं धनमाहृत्य
आचार्याय प्रियं धनमाकृत्य आचार्याय प्रियं धनमाकृत्य प्रजातन्तुं मां व्यवच्छेत्सीः प्रजातन्तुं मा व्यवच्छेसीः प्रजातन्तुं मा व्यवच्छेसीः आचार्याय प्रियं धनमाहृत्य प्रजा आचार्याय प्रियं धनमाकृत्य प्रजा आचार्याय प्रियं धनमाकृत्य प्रजा आचार्याय प्रियं धनमाहृत्य प्रजातन्तुं मा व्यवच्छेत्सीः आचार्याय प्रियं धनमावृत्य प्रजातन्तुं मा व्यवच्छेत्सीः आचार्याय प्रियं धनमावृत्य प्रजातन्तुं मा व्यवच्छेत्सीः सत्यान्न प्रमदितव्यम् सत्यान्न प्रमतितव्यं सत्यान्न प्रमतितव्यम् धर्मान्न प्रमदितव्यम् धर्मान्न प्रमतितव्यम् धर्मान्न प्रमतितव्यम् कुशलान्न प्रमदितव्यम् कुशलान्न प्रमतितव्यम् कुशलान्न प्रमतितव्यम् भूत्यैन्न प्रमदितव्यम् भूत्यैन प्रमतितव्यम् भूत्यैन प्रमतितव्यम् स्वाध्याय प्रवचनाभ्याम् स्वाध्याय प्रवचनाभ्याम् स्वाध्याय प्रवचनाभ्याम् स्वाध्याय प्रवचनाभ्याम् न प्रमदितव्यम् स्वाध्याय प्रवचनाभ्याम् न प्रमतितव्यम् स्वाध्याय प्रवचनाभ्याम् न प्रमतितव्यम् देवपितृकार्याभ्याम् न प्रमदितव्यम् देवपितृकार्याभ्यां न प्रमतितव्यम् देवपितृकार्याभ्यां न प्रमदितव्यम् मातृदेवो भव मातृदेवो भव मातृदेवो भव पितृदेवो भव पितृदेवो भव पितृदेवो भव आचार्यदेवो भव आचार्यदेवो भव आचार्यदेवो भव अतिथिदेवो भव अतिथिदेवो भव अतिथिदेवो भव यान्यनवद्यानि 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 कर्माणि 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 यान्यनवद्यानि कर्माणि यान्यनवद्यानि कर्माणि यान्यनवद्यानि कर्माणि तानि सेवितव्यानि तानि सेवितव्यानि तानि सेवितव्यानि नो इतराणि नो इतराणि नो इतराणि यान्यस्माकगुं सुचरितानि
यान्यस्माकगुं सुचरितानि यान्यस्माकगुं सुचरितानि तानि त्वयोपास्यानि तानि त्वयोपास्यानि तानि त्वयोपास्यानि रामनाथन जी नो इतराणि नो इतराणि नो इतराणि ये के चास्म एके चास्म श्रेयागुंसो ब्राह्मणाः श्रेयागुंसो ब्राह्मणा श्रेयागुंसो ब्राह्मणा चास्मच्छ्रेयागुंसो ब्राह्मणाः चास्मश्रेयागुंसो ब्राह्मणा चास्मश्रेयागुंसो ब्राह्मणा கிடையாது இச்சு இச்சு அப்புறம் ச ஓகே चास्मच्छ्रेयागुंसो ब्राह्मणाः चास्मच्छ्रेयागुंसो ब्राह्मणा चास्मच्छ्रेयागुंसो ब्राह्मणा ये के चास्मच्छ्रेयागुंसो ब्राह्मणाः ये चे चास्मच्छ्रेयागुंसो ब्राह्मणा एके चास्मच्छ्रेयागुंसो ब्राह्मणा तेषां त्वयासनेन देशां त्वयासनेन प्रश्वसितव्यम् प्रस्वतिसव्यम् प्रस्वसितव्यम् प्रश्वसितव्यम् प्रश्वसितव्यम् तेषां त्वयासनेन प्रश्वसितव्यम् तेषां त्वयसनेन प्रश्वसितव्यम् तेषां त्वयवसनेन प्रशवसितव्यम् तेषां त्वयासनेन प्रश्वसितव्यम् तेषां त्वयासनेन प्रश्वसितव्यम् तेषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया देयम् श्रद्धया तेयम् श्रद्धया तेयम् अश्रद्धया देयम् अश्रद्धया तेयम् अश्रद्धया तेयम् श्रिया देयम् श्रिया देयम् श्रिया देयम् प्रिया देयम् प्रिया देयम् प्रिया देयम् प्रिया देयम् प्रिया देयम् प्रिया देयम् संविदा देयम् संविदा देयम् संविदा देयम् अतयदि ते अतयति दे कर्म विचिकित्सा वा कर्म विचिकित्सा वा कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् वृत्तविचिकित्सा वा स्यात् वृत्तविचिकित्सा
वृत्तविचिकित्साव्या स्यात् वृत्तविचिकित्सा वा स्यात् वृत्तविचिकित्साव्या सात् वा स्यात् वृत्तविचिकित्साव्या स्यात् वृत्तविचिकित्साव्या सात् वा स्यात् वा स्यात् वा स्यात् वृत्तविचिकित्सा वा स्यात् वृत्तविचिकित्सा वा स्यात् वृत्तविचिकित्सा वा स्यात् अथ यदि धे कर्म विचिकित्सा अत यति दे कर्म विचिकित्सा वा अत इति दे कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् वृत्तविचिकित्सा वा स्यात् वृत्तविचिकित्सा वा स्यात् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् अत यति दे कर्म विचिकित्सा वा अत यति दे कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् अत यति दे कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् अथ यदि धे कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् अत यति ते कर्म विचिकित्सा वा विचिकित्सा वा स्यात् अत यति दे कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् ये तत्र ब्राह्मणा राजशेखर जी नमस्ते जी। ये तत्र ब्राह्मणा ये तत्र ब्राह्मणा ये तत्र ब्राह्मणा सम्मर्षिणः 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 ये तत्र ब्राह्मणा सम्मर्षिणः ये तत्र ब्राह्मणा सम्मर्षिणः ये तत्र ब्राह्मणा सम्मर्षिणः युक्ता आयुक्ताः युक्ता युक्ताः युक्ता युक्ताः अलोक्षा धर्मकामा स्युः अलूक्षा धर्मकामा स्युः अलूक्षा धर्मकामा स्युः यथा ते तत्र वर्तेरन् यथा ते तत्र वर्तरेन् यथा ते तत्र वर्तेरन् यथा ते तत्र वर्तेरन् यथा ते तत्र वर्तेरन् यथा ते तत्र वर्तेरन् तथा तत्र वर्तेताः तथा तत्र वर्तेताः तथा तत्र वर्तेताः अथाभ्याख्यातेषु अथाप्याख्यादेषु अथाभ्याख्यादेषु ये तत्र ब्राह्मणा ये तत्र ब्राह्मणाः ये तत्र ब्राह्मणाः
ये तत्र ब्राह्मणा सम्मर्षिणः ये तत्र ब्राह्मणा सम्मर्षिणः ये तत्र ब्राह्मणा सम्मर्षिणः युक्ता आयुक्ताः युक्ता अयुक्ताः युक्ता अयुक्ताः अलोक्षा धर्मकामा स्युः अलुक्षा धर्मकामा स्युः अलुक्षा धर्मकामा स्युः यथा ते तेषु वर्तेरन् यथा ते देषु वर्तेरन् यथा ते देषु वर्तेरन् तथा तेषु वर्तेताः तथा तेषु वर्तेताः तथा तेषु वर्तेताः येष आदेशः येष आदेशः येष आदेशः येष उपदेशः येष उपदेशः येष उपदेशः एषा वेदोपनिषत् येषा वेदोपनिषत् येषा वेदोपनिषत् एतदनुशासनम् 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 एवमुपासितव्यम् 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 एवमुचैतदुपास्यम् एवमुचैददुपास्यम् एवमुचैददुपास्यम् राघवन्जी शन्नो मित्रशं वरुणः सन्नो मित्रसं वरुणः सन्नो मित्रसं वरुणः शन्नो भवत्वर्यमा सन्नो भवत्वर्यमा सन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः सन्न इन्द्रो बृहस्पतिः सन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः सन्नो विष्णुरुक्रमः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमो ब्रह्मणे नमो ब्रह्मणे नमस्ते वायो नमस्ते वायो नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं धर्मासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं धर्मासि त्वमेव प्रत्यक्षं धर्मासि त्वामेव प्रत्यक्षं त्वामेव प्रत्यक्षं त्वामेव प्रत्यक्षं ब्रह्मावादिशं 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 त्वामेव प्रत्यक्षं ब्रह्मावादिशं त्वामेव प्रत्यक्षं ब्रह्मावादिशं त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं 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 सत्यमवादिशं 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 तन्मामावीत् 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 तद्वक्तारमावीत्
तद्वक्तारमावीते तद्वक्तारमावीते आवीन्माम् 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 आवीद् वक्तारम् आवीत् भक्तारम् आवीत् वक्तारम् आवीद् वक्तारम् आवीत् वक्तारम् आवीत् वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः Congrats. Nicholas. Congrats. சொல்லுங்க கலப்பஞ்சி கலப்பஞ்சி சொல்லுங்க மியூட்ல இருக்கீங்க இல்ல உங்க வீடியோ வரல. ஐயோ, இல்லையா? இல்லையா? எனக்கு ஒரு வருதுஜி எனக்கு வரல. தெரியல. Maybe ஏதாவது இன்டர்நெட் problem ப்ராப்ளம். ஓகே ஓகே ஸ்ரீநிதி ஜி ஓகே ஸ்ரீநிதி ஜி Okay. हरि ओम जी। अहं वृक्षस्य रेरिवा अहं वृक्षस्य हिरेरिवा अहं वृक्ष விருட்சஸ்தரேரிவா. இது எங்க இருக்கு ஜி? இங்க இப்ப சொன்னது இருக்கு இன்னைக்கு எதுல இருந்து நடத்த ஆரம்பிச்சோனோ அங்க இருந்து இருக்குது அதான் பழசுல இருக்கு. अहं वृक्षस्य रेरिवा अहं शरीरं अहं वृक्षस्य हिरेरिवा कीर्तिः पृष्ठं गिरेरिव कीर्तिपृष्ठं गिरेरिवा कीर्तिपृष्ठं गिरेरिवा ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि ऊर्ध्वपवित्रो वाजिनी ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि समृतमस्मि समृतमस्मि ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणगुं सवर्चसम् प्रविणगुं स्वरचसं प्रविणगुं स्वरचसं द्रविणगुं सवर्चसम् प्रविणगुं सवर्चसं प्रविणगुं सवर्चसं सुमेधा अमृतोक्षितः सुमेधा अमृतोक्षितः सुमेधा अमृतोक्षितः इति त्रिशङ्गोर्वेदानुवचनम् इति त्रिशङ्गोर्वेदानुवचनम् इति त्रिशङ्गोर्वेदानुवचनम् वेदमनोच्याचार्योऽन्ते वासिनमनुशास्ति वेदमनुचार्यो वेदमनुच्याचार्योऽन्ते वासिनमनुशास्ति वेदमनुच्याचार्यो देवासिनमनुचास्ति
वेदमनुष्याचार्यो देवासीनमनुचास्ति सत्यं वद सत्यं वद सत्यं वद धर्मं चर धर्मं चर धर्मं चर स्वाध्यायान्मा प्रमदः स्वाध्यायान्मा प्रमदः स्वाध्यायान्मा प्रमदः शेखर जी, श्रीविद्या जी हैं, वही हैंड वाज रेज्ड. By mistake, Oh, okay. शेखर जी சொல்லுங்க. Ah, आचार्याय प्रियं दानमाहृत्य प्रजातन्तुं मां व्यवच्छेत्स्थिः. आचार्याय प्रियं धनमाहृत्य प्रजादन्तुं मा व्यवच्छेत्सिः. आचार्याय प्रियं धनमाहृत्य प्रजादन्तुं मा व्यवच्छेत्सिः. सत्यान्न प्रमदितव्यम् सत्यान्यप्रमदितव्यम्. सत्यान्नप्रमदितव्यम्. धर्मान्न प्रमदितव्यम् धर्मान्नप्रमदितव्यम्. धर्मान्नप्रमदितव्यम्. कुशलान्न प्रमदितव्यम् कुशलान्नप्रमदितव्यम्. कुशलान्नप्रमदितव्यम्. भूत्यैन्न प्रमदितव्यम् बोध्यैन प्रमदितव्यम्. बोध्यैन प्रमदितव्यम्. स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यम्. स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यम्. अस्तु महोदय, धन्यवादः. देवपितृकार्याभ्यां न प्रमदितव्यम् சொல்லு அவரு. देवपितृकार्याभ्यां न प्रमदितव्यम् देवपितृकार्याभ्यां न प्रमदितव्यम्. देवपितृकार्याभ्यां न प्रमदितव्यम्. मातृदेवो भव मातृदेवो भव. मातृदेवो भव. पितृदेवो भव पितृदेवो भव. पितृदेवो भव. आचार्यदेवो भव आचार्यदेवो भव. आचार्यदेवो भव. अतिथिदेवो भव अतिथिदेवो भव. अतिथिदेवो भव. यान्यनवध्यानि कर्माणि यान्यनवध्यानि कर्माणि. यान्यनवध्यानि कर्माणि. तानि सेवितव्यानि तानि सेवितव्यानि. तानि सेवितव्यानि. नो इतराणि नो इतराणि. नो इतराणि. यान्यस्माकं सुचरितानि यान्यस्माकं सुचरितानि. यान्यस्माकं सुचरितानि. तानि तानि सेवितव्या तानि त्वयोपास्यानि तानि त्वयोपास्यानि. तानि त्वयोपास्यानि. सभापति जी नो इतराणि नो इतराणि
एके चास्मच्छ्रेया गुंसो ब्राह्मणाः एके चास्मश्रयो पुंसो ब्राह्मणाः एके चास्मश्रयो पुंसो ब्राह्मणाः एके चास्मच्छ्रेया गुंसो ब्राह्मणाः एके चास्मश्रेया पुंसो ब्राह्मणाः एके चास्मश्रेया पुंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यम् तेषां त्वयासनेन प्रश्वसितव्यम् तेषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया ध्येयम् श्रद्धया देयम् श्रद्धया देयम् अश्रद्धया ध्येयम् अश्रद्धया देयम् अश्रद्धया देयम् श्रिया ध्येयम् श्रिया देयम् श्रिया देयम् प्रिया ध्येयम् क्रिया देयम् क्रिया देयम् भिया ध्येयम् पिया देयम् पिया देयम् संविदा ध्येयम् संविदा देयम् संविदा देयम् अत यदि ते कर्म विचिकित्सा वा वृत्त विचिकित्सा वा स्यात् अत यदि ते कर्म विशिकित्सा वा वृत्त विशिकित्सा वा स्यात् अत यदि ते कर्म विशिकित्सा वा वृत्त विशिकित्सा वा स्यात् अत यदि ते कर्म विचिकित्सा वा वृत्त विचिकित्सा वा स्यात् अत यदि ते कर्म विशिकित्सा वा वृत विशिकित्सा वा स्यात् अत यदि ते कर्म विशिकित्सा वा वृत्त विशिकित्सा वा स्यात् शकुंतला जी इरुक्कीला हरि ओम जी एतत्र ब्राह्मणा सम्मर्षिणः ये तत्र ब्राह्मणा सम्मर्षिणः ये तत्र ब्राह्मणा सम्मर्षिणः युक्ता आयुक्ताः युक्ता आयुक्ताः युक्ता आयुक्ताः अलोक्षा धर्मकामा स्युः अलोक्षा धर्मकामा स्युः अलोक्षा धर्मकामा स्युः यथा ते तत्र वर्तेरन् यथा ते तत्र वर्तेरन् यथा ते तत्र वर्तेरन् तथा तत्र वर्तेताः तथा तत्र वर्तेथाः तथा तत्र वर्तेथाः अथाभ्याख्यातेषु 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 ये तत्र ब्राह्मणा सम्मर्षिणः ये तत्र ब्राह्मणा सम्मर्षिणः ये तत्र ब्राह्मणा सम्मर्षिणः युक्ता आयुक्ताः युक्ता आयुक्ताः युक्ता आयुक्ताः अलोक्षा धर्मकामा स्युः अलोक्षा धर्मकामा स्युः अलोक्षा धर्मकामा स्युः यथा ते तेषु वर्तेरन् यथा ते तेषु वर्तेरन् यथा ते तेषु वर्तेरन् तथा तेषु वर्तेताः
तथा तेषु वर्तेथाः तथा तेषु वर्तेथाः एष आदेशः येष आदेशः येष आदेशः एष उपदेशः येष उपदेशः येष उपदेशः एषा वेदोपनिषत् येषा वेदोपनिषत् येषा वेदोपनिषत् एतदनुशासनम् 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 एवमुपासितव्यम् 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 एवमुचैतदुपास्यम् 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 अहं वृक्षस्लेन् சொல்லிடுவோமா अहं वृक्षस्य रेरिव कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणगुं सवर्चसं सुमेधा अमृतोक्षितः इति त्रिशङ्गोर्वेदानुवचनम् वेदमनोच्याचार्योऽन्ते वासिनमनुशास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः आचार्याय प्रियं धनमाहृत्य प्रजातन्तुं मां व्यवच्छेत्सीः सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूत्येन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यं देवपितृकार्याभ्यां न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवध्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चास्मत्श्रेयागुंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यं श्रद्धया देयम् अश्रद्धया देयं श्रिया देयं क्रिया देयं धिया देयं संविदा देयम् अत यदिदे कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् एतत्र ब्राह्मणा संहर्षिणः युक्ता आयुक्ताः अलोक्षा धर्मकामा स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेताः अथाभ्या आख्या तेषु एतत्र ब्राह्मणा संहर्षिणः युक्ता आयुक्ताः अलोक्षा धर्मकामा स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेताः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् शन्नो मित्रः शं वरुणः
शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वा एव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मावीत् तद्वक्तारमावीत् आवीन्माम् आवीत् वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ स्वस्ति यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि समक्षपुरुषोत्तम अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर हरि ओम तत्सत् ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शांति शांति शांतिः हरिः ओम श्री गुरुभ्यो नमः हरिः ओम next week we'll start నమస్కారం గురుజీ next week we'll start பண்ணுவோம் number 1 second we'll start with the reverse பண்ணிட்டு we'll start with Brahmanandam okay very good thank you हरि ओम जी हरि ओम हरि ओम हरि ओम हरि ओम जी हरि ओम सुनो गीता जी हरि ओम जी प्रमादितव्यम என்ன அர்த்தம் ஜி அல்லது